केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। अद्य रसवत् प्रेय ऊर्जस्वी समाहितनाम अलङ्काराणां विवरणं पश्यामः। रसभावौ तदाभासौ भावस्य प्रशमस्तथा गुणीभूतत्वमायान्ति यदालङ्कृतयस्तदा रसवत् प्रेय ऊर्जस्वी समाहितमिति क्रमात्। तदाभासौ इत्यस्य कोऽर्थः रसाभासो भावाभासश्च इत्यर्थः। तत्र रसयोगात् रसवदलङ्कारः भवति। इदानीम् अस्य किञ्चित् विवरणं पश्यामः। इदानीं भवन्तः जानन्ति काव्ये रसः एव आत्मा भवति इति। रसः कदा आत्मा भवति? रसः एव अलङ्कारेभ्यः गुणेभ्यः पुनः सर्वेभ्यः तत्त्वेभ्यः यदा प्रधानतया तिष्ठति तदा आत्मा भवति रसः। तदा तत्र रसः इत्येव व्यवहारः। अलङ्कारानपि भवन्तः जानन्ति। अलङ्काराः कीदृशाः भवन्ति? कटककुण्डलवत् बाह्याः भवन्ति। उपमा अनुप्रास इत्यादयः यथा। तर्हि रसः कथम् अलङ्कारः भवति? न भवति न वा? रसः सदापि अलङ्कार्यः भवति। अलङ्काराः तम् अलङ्कुर्वन्ति इति कारणात्। किन्तु परिस्थितिः एवमस्ति यत् रसः सदापि प्रधानः एव भवति सर्वेषु काव्येषु इति वक्तुं न शक्यते। कदाचित् किं भवति? अन्यः कश्चन वाक्यार्थः प्रधानः भवति, रसः तस्य पोषकः भवति। तादृशसन्दर्भे रसः गौणः जातः। अन्यस्य वाक्यार्थस्य उपकारकः इति हेतोः गौणः जातः। तथा रसस्य गौणता यत्र सम्भवति तत्र रसवदलङ्कारः इति उच्यते। कुतः इति चेत् तदा रसः उपमा अनुप्रासादिवत् अलङ्कारः भवति। प्राधान्यं नास्ति खलु। प्राधान्यं तु अन्यवाक्यार्थस्य वर्तते। अतः रसः तत्र प्रधानः न भवति इति कारणात् तत्र रसः इति नोच्यते। किमुच्यते? रसः अलङ्कारः इति उच्यते। स एव रसवदलङ्कारः भवति। तथैव रसाभासः यदि भावः यदि तथा अन्यवाक्यार्थस्य अङ्गं भवति तदा अन्यः अलङ्कारः भवति। प्रेय अलङ्कारः एवमित्यादि। तद् अग्रे पश्यामः। इदानीं कारिकायाः अर्थः। रसवत् प्रेय ऊर्जस्वी समाहिताख्याः चत्वारः रसविषयकाः अलङ्काराः सन्ति। यत्र रसः अन्यस्य रसस्य अङ्गं याति तत्र रसवदलङ्कारो भवति। अन्यस्य रसस्य अथवा अन्यवाक्यार्थस्य। तत्र रसः भावस्याङ्गतां याति यत्र तत्र प्रेयो नामकः अलङ्कारः भवति। रसः रसस्य वा अन्यवाक्यार्थस्य वा अङ्गं यदि भवति तदा रसवदलङ्कारः। रसः भावस्य अङ्गं यदि भवति तर्हि प्रेयोऽलङ्कारः। यत्र रसाभासः भावस्याङ्गं भवति तत्र ऊर्जस्वी नामकः अलङ्कारः। यत्र च भावस्य प्रशमः वर्ण्यते तत्र समाहितनामकः अलङ्कारः भवति। कारिकार्थं पश्यामः। तदाभासौ इति अस्ति। रसः भावः इति तु जानाति भवान्। रसभावौ तदाभासौ। तदाभासौ इत्युक्ते रसाभास
भावाभासयोः तत्र तत्र इति उक्तं खलु। यत्र तेषु चतुर्विधेषु रसवदादि अलङ्कारेषु रसवत् प्रेय ऊर्जस्वी समाहितेषु अलङ्कारेषु रसः अङ्गरूपेण अवस्थितः भवति, तत्र रसवन्नामकः अलङ्कारः नाम रसवदलङ्कारः। अस्य उदाहरणं तु अस्ति, पूर्वम् इदं पद्यं तु पठितमेव, अयं स रशनोत्कर्षी इत्यादि। अत्र मृतस्य भूरिश्रवसः छिन्नं भुजम् अवलोक्य तस्य पत्न्यः विलपन्ति। अत्र विप्रलम्भनामकः शृङ्गारः करुणरसस्य अङ्गरूपेण निबद्धः वर्तते। अत्र जानाति खलु करुणरसस्य प्राधान्यमस्ति। महाभारतयुद्धे भूरिश्रवाः मृतः वर्तते, तस्य पत्नी आगत्य तस्य खण्डितं हस्तं दृष्ट्वा पूर्वं शृङ्गारसन्दर्भे एषः करः किं किं करोति स्म इति एतस्य वर्णनमस्ति। तेन किं भासते, आपाततः शृङ्गाररसः अस्ति इति भासते, किन्तु वास्तवं किं, सन्दर्भः करुणरसस्य अस्ति, सः मृतः खलु, अतः तेन करुणरसः प्रधानः। स्मरणं क्रियते खलु तया, एवमेवं क्रियते स्म इति शृङ्गारपरकः अर्थः, सः करुणरसस्य अङ्गं भवति। तेन रसः रसस्य अङ्गं जातं, शृङ्गाररसस्य करुणरसस्य अङ्गं जातं। तेन अत्र कः अलङ्कारः भवति, रसवन्नामकः अलङ्कारः भवति, रसवदलङ्कारः भवति। एवमेव अन्यस्यापि रसस्य अन्यरसाङ्गता यदि सिद्ध्यति तर्हि तत्रापि रसवदलङ्कारः भवति इति ज्ञातव्यम्। तत्र प्रेयोऽलङ्कारः ज्ञातं खलु, रसः भावस्य अङ्गं भवति। तस्य एकम् उदाहरणम् एवं दत्तं विश्वनाथेन। आमीलितालस विवर्तिततारकाक्षी मत्कण्ठबन्धन दरश्ल्यथबाहुवल्लीं प्रस्वेदवारिकणिकाचितगण्डबिम्बां संस्मृत्य तामनिशमेति न शान्तिमन्तः। अत्र संभोगशृङ्गारः रसः सः स्मरणाख्यभावस्य अङ्गं भवति, स्मरणं, स्मृतिः। सः विप्रलम्बस्य अङ्गं भवति। इदानीं विवरणं पश्यन्तु। प्रकृष्टप्रियत्वात् प्रेयः इति उक्तं तेन। प्रकृष्टप्रियं, प्रियं नाम प्रियं, तत् जानन्ति। प्रकृष्टप्रियं नाम अत्यन्तं प्रियम् इत्यर्थः। कवीनां सहृदयानां च प्रियता अत्र वर्तते, अतः प्रेय अलङ्कारः इति उच्यते। श्लोकस्यार्थः सन्दर्भः भवति। इयं कस्यचित् विरहिणः सखायं प्रति उक्तिः। आमीलिते ईषत् सङ्कुचिते किञ्च अलसं मन्दं यथा स्यात् तथा निवर्तिते चञ्चले तारके कनीनिके ययोः तथा भूते अक्षिणी यस्याः ताम् कण्ठबन्धने इत्यर्थः। आलिङ्गनक्रियायां नाम कण्ठबन्धने, मत्कण्ठबन्धने, आलिङ्गनक्रियायां दरश्लथा ईषत् सालसा इत्युक्ते आलस्यसहिता, बाहुवल्ली भुजलता यस्याः सा तथा विधां, किञ्च प्रस्वेदवारिकणिकाभिः रतिश्रमवशात् समुद्भूतस्वेदजलबिन्दुभिः अचितौ व्याप्तौ
गण्डबिम्बौ कपोलयुग्मं यस्याः ताम् नाम पूर्वानुभूतां नायिकाम् अनिशं निरन्तरं संस्मृत्य स्मरणं कृत्वा मम अन्तःकरणं शान्तिं न ह्येति न हि लभते। एवं संभोगशृङ्गारः स्मरणाभावस्य अङ्गं भवति। स्मृतिनामकस्य अङ्गरूपेण यद्वर्तते तस्मात् प्रेयोऽलङ्कारः शृङ्गारस्य च अङ्गत्वं स्मृतेः परिपोषकत्वात् तां स्मृतिमेव तत् पोषयति। अतः प्रेयोऽलङ्कारः भवति। अत्र शृङ्गारः स्मृतिरूपभावस्य अङ्गं भवति खलु। अपि च स्मृतिः तत्र विप्रलम्बस्य अङ्गं भवति। अग्रे ऊर्जस्वी अलङ्कारः। ऊर्जः नाम बलम्। अनौचित्यप्रवृत्तौ तत्र ऊर्जस्वी अलङ्कारः भवति। अनौचित्यप्रवृत्तौ बलम् ऊर्ज इत्यभिधीयते। बलं यत्र अनौचित्ये प्रसार्यते, बलप्रयोगः क्रियते अनुचितसन्दर्भे, अनुचितवस्तूनि एवमित्यादि, तदत्र अस्ति इति ऊर्जस्वी। वनेऽखिलकलासक्ताः परिहृत्य निजस्त्रियः त्वद्वैरिवनितावृन्दे पुलिन्दाः कुर्वते रतिम्। हे राजन्, वने अरण्ये अखिलकलासक्ताः सकलकलाभिज्ञाः निजस्त्रियः सपत्नीः परित्यज्य पुलिन्दाः शबराः त्वद्वैरिवनितावृन्दे तव शत्रूणां रमणीसमूहे रतिं स्नेहं कुर्वन्तीति यावत्। अत्र शृङ्गारभावः राजविषयकरतिभावस्य अङ्गं वर्तते। शृङ्गार आभासः इति भवेत्। शृङ्गाररसस्य आभासः राजविषयकरतिभावस्य अङ्गं वर्तते। एवमेव राजविषयिण्या रतेः अङ्गरूपेण उपनिबद्धस्य भावाभासरूपस्य ऊर्जस्य हेतोः तदूर्जस्वीनामकालङ्कारः भवति इत्यस्य उदाहरणं वर्तते। समाहितं नाम परिहारः इत्यर्थः। अविरलकरवालकम्पनैः भ्रुकुटीतर्जनगर्जनैः मुहुः ददृशे तव वैरिणां मदः स गतः क्वापि तवेक्षणेक्षणात्। समाहितनामकः अलङ्कारः तत्र भवति यत्र कस्यचित् भावस्य प्रशमनं वर्ण्यते। समाहितस्य उदाहरणम् अविरलकरवाल इत्यादि पद्यम्। इयं कस्यचन राज्ञः प्रशंसा। तथा च अस्य अर्थः भवति, हे राजन्, हे नृप, तव भवतः वैरिणां शत्रूणाम् अविरलं निरन्तरं करवालस्य कृपाणस्य यानि कम्पनानि तैः भ्रुकुटेः तर्जनैः तव पक्षमाश्रित्य छिन्दी भिन्दी इति वाक्यरूपैः भर्त्सनैः गर्जनैश्च हुङ्कारादिभिश्च यः मदः अस्माभिः दृष्टः सः तवेक्षणे तवावलोकनकाल एव क्षणमात्रेणैव क्वापि कुत्रापि गतः पलायितः। अत्र प्रतिपादितस्वरूपस्य मदनामकस्य भावस्य प्रशमनात् समाहितनामकः अलङ्कारः वर्तते।
अत्र मदाख्यभावस्य प्रशमो राजविषयरतिभावस्य अङ्गम् इत्युक्तम्। क्रमेण तस्य उदाहरणम् उच्यते। कस्य? इदानीं भावोदय, भावसन्धि, भावशबलता नामानः अलङ्काराः इति। भावोदयः कस्यचित् भावस्य उदयः। द्वयोः भावयोः सन्धिः भावसन्धिः इति उच्यते। बहूनां भावानाम् एकत्रावस्थितिः भावशबलता इति उच्यते। इदानीं प्रथमतया भावोदयस्य उदाहरणं पश्यामः। मधुपानप्रवृत्तास्ते सुहृदि सह वैरिणः श्रुत्वा कुतोऽपि त्वन्नाम लेभिरे विषमां दशाम्। कदाचित् केचन मित्राणि मधुपाने रताः सन्ति। मधुपानप्रवृत्ताः ते, नाम अत्रापि कस्यचित् राज्ञः प्रशंसा अस्ति। हे राजन्, सुहृद्भिः मित्रैः सह मधुपानप्रवृत्ताः नाम मदिरापाने संलग्नाः ते वैरिणः तव शत्रवः कुतोऽपि केनापि पुरुषेण त्वन्नाम भवतो नाम श्रुत्वा श्रवणं कृत्वा विषमां सङ्कटमयीं दशाम् अवस्थां लेभिरे। अत्र सन्दर्भः एवमस्ति। कानिचन मित्राणि मदिरापानं कुर्वन्तः सन्ति। ते राज्ञः वैरिणः भवन्ति। केनापि पुरुषेण राज्ञः नाम उच्चारितं। तत् श्रवणमात्रेणैव एते अत्यन्तं भीताः अभवन् इति। इत्युक्ते यस्य राज्ञः नाम श्रुतं तैः तस्य राज्ञः प्रशंसापरम् इदं पद्यं भवति। अत्र त्रासः, सञ्चारी भावः, व्यभिचारी, तस्य उदयः वर्णितः। तेषां मनसि भीतिः जाता, त्रासः जातः इति। सः भावः राजविषयिण्याः रतेः अङ्गमस्ति। अत एव अत्र भावोदयनामकः अलङ्कारः उच्यते। अस्मिन् पद्ये औत्सुक्य, लज्जा इत्यादि सन्धिः वर्तते। तादृशमेकम् उदाहरणं ददाति। जन्मान्तरेण रमणस्याङ्गसङ्गसमुत्सुका सलज्जा चान्तिके सख्याः पातुः नः पार्वती सदा। भावसन्धेः उदाहरणम्। जन्मान्तरेण रमणस्य, जन्मान्तरे नाम पूर्वस्मिन् जन्मनि भव इति। जन्मान्तरेणः पूर्वजन्मनः यः रमणः पतिः तस्य भगवतः शिवस्य। अङ्गसङ्गसमुत्सुका शरीरसम्बन्धाय उत्कण्ठिता। सख्याः नाम वयस्यायाः अन्तिके सविधे सलज्जा लज्जान्विता पार्वती गौरी नः अस्मान् सदा पातु। औत्सुक्यलज्जयोः सन्धिः पार्वतीविषयकस्य रतिभावस्य अङ्गं भवति। अत एव भावसन्धिनामकः अलङ्कारः वर्तते। अग्रे भावशबलता अलङ्कारः। पश्येत् कश्चिच्चल चपल रे कात्वराहं कुमारी हस्तालम्बं वितरहः व्युत्क्रमः क्वासि यासि। इत्थं पृथ्वीपरिव्रढ भवद्विद्विषोरण्यवृत्तेः कन्या कञ्चित् फलकिसलयान्याददानाभिधत्ते। अत्र अयं श्लोकः संस्तूयमानस्य राज्ञः शत्रुनृपतेः कन्यकायाः तस्याः कामुकेन सह उक्तिप्रत्युक्तिरूपः वर्तते। रे चपल
स्वच्छन्दाचरणशीला। चल नाम इतः दूरम् अपसर। कश्चित् कोऽपि तटस्थः पुरुषः पश्येत, आवाम् अवलोकयेत्। दृष्ट्वा च आवयोः दुश्चरित्रं शङ्केत इति तस्याः उक्तिरस्ति। का त्वरा? एतादृश्याः तव त्वरायाः कारणं किम् इति कामुकस्य उक्तिरस्ति। अहं कुमारी, अविवाहिता अस्मि, अत एव तव मयि स्वल्पमपि प्रेम प्रकाशितं स्यात् तदा महान् अनर्थो जायेत इति तस्याः उक्तिः। हस्तालम्बं, हस्तस्य आलम्बं मयि देहि इति कामुकस्य उक्तिः। हहः कष्टं कष्टम् इति तस्याः उक्तिः। व्युत्क्रमः, राजकन्यया भवत्या सह निर्धनस्य मम अनर्थाचरणम् इति कामुकस्य उक्तिः। इत्युक्त्वा क्वचित् याते यूनि कन्या प्रावोचत्, क्वासि हे तरुण, कुत्र वर्तसे, कुत्र यासि? पृथ्वीपरिव्रढ पृथ्वीपते राजन् अरण्यवृत्तेः वनवासिनः भवद्विद्विषः भवच्छत्रोः कन्या कुमारी। फलकिसलयानि फलपल्लवदलानि आददाना गृह्णन्ति सति इत्थम् अनेन प्रकारेण कञ्चित् तरुणं कामुकम् अभिधत्ते। अस्मिन् श्लोके शङ्का, असूया, धृति, स्मृति, श्रम, दैन्य, विबोध, औत्सुक्य इत्यादीनां सञ्चारिभावानां मिश्रणं विद्यते इति भावशबलतायाः उदाहरणं भवति। अग्रे अन्यं कञ्चन विषयं प्रस्तौति। एतेषां नाम अत्र इह केचिदाहुः इति। वाच्यवाचकरूप अलङ्करणमुखेन रसाद्युपकारकाः एव अलङ्काराः। रसादयस्तु वाच्यवाचकाभ्याम् उपकार्याः एव इति तेषाम् अलङ्कारता भवितुं न युक्ता इति वदन्ति। एतेषां रसवदादि अलङ्काराणां विषये केचित् आलङ्कारिकाः एवं वदन्ति इत्यर्थः। रसवदादिनामक अलङ्कारः न युज्यते। यथा अलङ्काराः शरीरस्य शोभां वर्धयन्ति, गुणाः आत्मनः उपकारकाः भवन्ति, तथैव अनुप्रासादिकाः उपमादिकाश्च अलङ्काराः काव्यशरीरभूतौ शब्दार्थौ भूषयन्तौ काव्यात्मभूतं रसम् उपकुर्वन्ति इति तेषाम् अलङ्कारत्वं तु उचितं। परन्तु रसभावादिकास्तु सदा अलङ्कार्या एव, अत एव ते कदापि अलङ्काराः न भवन्ति इति केचन वदन्ति। अन्ये तु रसाद्युपकारमात्रेण इह अलङ्कृतिव्यपदेशः भाक्तः चिरन्तनप्रसिद्ध्या अङ्गीकार्यः एव इति केचन वदन्ति। अन्ये काव्याचार्याः एवं वदन्ति। प्राचीनाचार्याः रसवदादिनामक अलङ्कारं स्वीकृतवन्तः। अत एव प्रसिद्धिवशात् तेषाम् अलङ्कारत्वं स्वीकर्तव्यमेव। येन प्रकारेण रूपकादिकाः रसोपकारकाः सन्ति, तेनैव प्रकारेण रसवदादिका अपि रसम् उपकुर्वन्ति इति केषाञ्चन आचार्याणां मतम्। अपरे वदन्ति रसादि उपकारमात्रेण अलङ्कारत्वं मुख्यतः रूपकादौ वर्तते, वाच्यादि उपधानम् अजागलस्तनन्यायेन इति वदन्ति। एतेषाम् अभिप्रायः अस्ति केवलं रसादीनाम् उपकारकत्वादेव
प्रधानरूपेण अलङ्कारत्वं रसवदादीनामेव भवति। अत एव रसवदादीनामेव प्रधानरूपेण अलङ्कारत्वं। रूपकादिकास्तु प्रधानरूपेण अर्थादिकानामेव उपकारकाः सन्ति। अत एव रूपकादौ अलङ्कारशब्दस्य प्रयोगः अजागलस्तनन्यायेन भवति। अभियुक्तास्तु स्वव्यञ्जक वाच्यवाचकादि उपकृतैः अङ्गभूतैः रसादिभिः अङ्गिनः रसादेः वाच्यवाचकोपकारद्वारेण उपकुर्वद्भिः अलङ्कृतिव्यपदेशः लभ्यते। समासोक्तौ तु नायिकादिव्यवहारमात्रस्यैव अलङ्कृतिता, न तु आस्वादस्य। तस्य उक्त रीतिविरहात् इति मन्यते। नाम प्रामाणिकाः आचार्याः अभियुक्ताः नाम ते अभिददति यत् अङ्गभूताः रसादिकाः स्वव्यञ्जकैः शब्दैः अर्थैश्च उपकृताः सन्तः प्रधानस्य रसस्य उपकारं कुर्वन्ति। अत एव रसवदादिभ्यः अलङ्कारशब्दस्य साक्षात् प्रयोगः भवति। समासोक्तौ नायिकायाः व्यवहारमात्रस्य आरोपः अलङ्कार इति अभिधीयते। तदा आरोपजन्य आस्वादः अलङ्कारः न भवति, यतः सः उक्तलक्षणानुसारेण अलङ्कारः नास्ति। उक्तं चापि ध्वनिकारेण प्रधानेन्यत्र इत्यादि। रसादिकाः यत्र कस्यचित् अङ्गस्य अङ्गानि भवन्ति तत्र ते अलङ्कारशब्देन अभिधीयन्ते। इदानीं तत्तु ध्वनिकारेण उक्तमस्ति। प्रधानेन्यत्र वाक्यार्थे यत्राङ्गं तु रसादयः काव्ये तस्मिन् अलङ्कारो रसादिरिति मे मतिः इति। तदेव तदा यत् मया उक्तं तदेव। अन्यत्र वाक्यार्थे प्रधाने अन्यः कश्चन वाक्यार्थः यदि प्रधानः भवति, रसादयः अङ्गानि भवन्ति, तादृशकाव्ये रसाद्यलङ्कारः भवति। रसवदलङ्कारः, प्रेय, ऊर्जस्वी इत्यादि। एवं यदि च रसादि उपकारमात्रेण अलङ्कृतित्वं, तदा वाचकादिष्वपि ततः प्रसज्येत। एवं च यच्च कैश्चिदुक्तं रसादीनाम् अङ्गित्वे रसवदाद्यलङ्कारः अङ्गत्वे तु द्वितीयोदात्तालङ्कारः इति, तदपि परास्तम्। यदि रसादिकानाम् उपकारमात्रेण अलङ्कारत्वं स्यात्, तदा शब्दार्थयोः अपि अलङ्कारत्वं प्रसज्येत। एवञ्च इदं यदभिहितं यत् रसादीनाम् अङ्गित्वे रसवदाद्यलङ्काराः भवन्ति, तेषाम् अङ्गत्वे द्वितीय उदात्तालङ्कारः भवति इति, तदपि परास्तमिदानीं। यतः रसादीनां प्राधान्ये तु ध्वनिर्भवति, तेषाम् अप्राधान्ये च रसवदाद्यलङ्काराः जायन्ते। अत एव अत्र नास्ति उदात्तालङ्कारस्य विषयः। अग्रे संसृष्ट्यलङ्कारः। यद्येत एव अलङ्काराः परस्परविमिश्रिताः, तदा पृथगलङ्कारौ संसृष्टिः संकरस्तथा। संसृष्ट्यलङ्कारः पुनः संकरालङ्कारः, द्वयोः अपि एकस्यामेव कारिकायाम् उक्तमस्ति। परस्परविमिश्रितः, एकत्र मेलनं गताः, एते एव पूर्वं वर्णिताः शब्दालङ्काराः अर्थालङ्काराश्च पृथक् पार्थक्येन निर्देष्टुं योग्याः भवन्ति। तदा तेषां सम्मिश्रणेन संसृष्टिनामकः अलङ्कारः संकरालङ्कारश्च भवति। येन प्रकारेण लौकिकानामपि हारादिकानाम् अलङ्काराणां परस्परमिश्रणे सञ्जाते चारुत्वं पृथक् भवति, किञ्च तस्य अलङ्कारत्वमपि पृथक् भवति। तेनैव प्रकारेण
काव्ये ये भवन्ति अलङ्काराः, शब्दालङ्काराः, अर्थालङ्काराश्च, तेषां परस्परं मिश्रणे सति संसृष्टिसङ्कराख्यौ पृथगलङ्कारौ भवतः। यथा तदेव उक्तमस्ति वृत्तौ, यथा लौकिकालङ्काराणामपि परस्परमिश्रणे पृथक् चारुत्वेन भवति, पृथगलङ्कारत्वं तथा उक्तरूपाणां काव्यालङ्काराणामपि परस्परमिश्रिते संसृष्टिसङ्कराख्यौ पृथगलङ्कारौ इत्युक्तम्। तर्हि अत्र कारिकायां तु संसृष्टिसङ्करयोः एकत्र उक्तमस्ति, तर्हि पृथग्रूपेण तयोः लक्षणं किं भवति इत्येतत् पश्यामः। मिथः अनपेक्षम् एतेषां स्थितिः संसृष्टिरुच्यते। एतेषां नाम शब्दार्थालङ्काराणाम्। उपर्युक्तानां शब्दालङ्काराणाम् अर्थालङ्काराणां च, यत् एतावत् पर्यन्तं भवद्भिः शब्दार्थालङ्काराः पठिताः खलु, ते अलङ्काराः परस्परम् अनपेक्षं, निरपेक्षतया, नाम एकस्य अलङ्कारस्य कृते अन्यस्य अलङ्कारस्य उपकारत्वं वा अथवा यः कोऽपि सम्बन्धः न भवति। तथैव पृथक् पृथक् रूपेणैव परस्परं मिश्रणं भवति, तदा संसृष्टि अलङ्कारः भवति। इदानीं नीरक्षीरवत् सङ्करः तिलतण्डुलवत् संसृष्टिः इति सामान्यनियमः वर्तते। इत्युक्ते इदानीं नीरं क्षीरं च, जलं क्षीरं च यदि मिश्रीक्रियते तर्हि कथञ्चिदपि तत् पार्थक्यं न शक्यते पृथक् कर्तुं। किन्तु तिलतण्डुलयोः मिश्रणे कृते सति मिश्रणं तु भवति, परन्तु तिलं पृथगेव तिष्ठति, तण्डुलं पृथगेव तिष्ठति। कदाचित् अत्यन्तपरिश्रमेण तयोः पार्थक्यं कर्तुं शक्यते, किन्तु सङ्करे न शक्यते। अत एव अनपेक्षस्थितिः तिलतण्डुलवत् संसृष्टौ। द्वावपि अलङ्कारौ भवतः, किन्तु तत्र एकस्य अलङ्कारस्य अन्यस्मिन् अलङ्कारे मिश्रणं न भवति, नीरक्षीरवत्। उदाहरणं ददाति। देवः पायादपायान्नः स्मेरेन्दीवरलोचनः संसारध्वान्तविध्वंस हंसः कंसनिषूदनः इति अस्ति। अत्र श्लोकस्य अर्थः एवमस्ति। स्मेर इन्दीवरलोचनः, स्मेरं नाम स्मितयुक्तं विकसितं, इन्दीवरं कमलं, तद्वल्लोचने नेत्रे यस्य सः, संसारध्वान्तविध्वंस हंसः, संसारः चेतन अचेतनात्मकं जगदेव ध्वान्तः अन्धकारः, तस्य विध्वंसे विनाशने, हंसः नाम सूर्यः अत्र, किञ्च कंसनिषूदनः, कंसस्य एतन्नामकस्य राक्षसस्य निषूदनः हन्ता, देवः भगवान् श्रीकृष्णः नः अव्यात् अस्मान् अव्यात् अपायात् कष्टात् पायात् रक्षेत्। अत्र पायात् अपायात् इत्यत्र यमकालङ्कारः अस्ति। संसार इत्यादौ च अनुप्रासः स इति अनुवर्तितं खलु, अत एव अत्र उभयोः शब्दालङ्कारयोः संसृष्टिरस्ति, यमकानुप्रासयोः। पायादपायादिति यमकं, संसार इत्यादौ च अनुप्रासः इति। द्वयोः शब्दालङ्कारयोः संसृष्टिरस्ति। द्वितीये पादे उपमा संसारध्वान्तविध्वंस हंसः कंसनिषूदनः इति। द्वितीयार्धे च रूपकम् इति अर्थालङ्कारयोः संसृष्टिः। उभयत्रापि रूपकद्वयमस्ति। एवं शब्दार्थालङ्कारसंसृष्टिरस्ति। रूपकद्वयं नास्ति, द्वितीय पादे एकं रूपकं, किन्तु प्रथमपादे द्वयोः शब्दालङ्कारयोः संसृष्टिरस्ति खलु,
तौ शब्दालङ्कारौ रूपकालङ्कारेण संसृष्टौ भवतः इति वक्तव्यम्। रूपकालङ्कारः द्वयं नास्ति। पूर्वस्मिन् पादे द्वौ शब्दालङ्कारौ, द्वितीयपादे एकः रूपकालङ्कारः इति मत्वा एतेषां त्रयाणामपि पृथक् पृथक् रूपेण अवस्थितिः, एकेन सह अन्यस्य सम्बन्धः न वक्तव्यः। एवं रीत्या शब्दार्थालङ्कारसंसृष्टिः अस्मिन् पद्ये वर्तते। अग्रे शङ्करालङ्कारं पश्यामः अग्रिमे पाठे। सुकृति जनहृति परिलसित शुभवरद भाषा संस्कृतम् भुवन भाषा संस्कृतम् भवन भाषा संस्कृतम् भरत भुवि परिलसित काव्य मनोज्ञ